वाग्भट सूत्रस्थान अध्याय 4 रोगानुत्पादनीय चतुर्थोऽध्यायः अथातो रोगानुत्पादनीय अध्यायं व्याख्यास्यामः। इति स्महोरात्रयादयो महर्षयः वेगान् धारयित्वात् विण्मुत्रक्षत्रक्षुधां निद्राकाशश्रमश्वासजृम्भाश्रुच्छर्दिरेतसाम् अधो वातस्य रोधेन गुल्मोदावर्तर्कुक्लमाः वातमूत्रशकृत्सङ्गदृष्ट्यग्निवदरुद्गता स्नेहस्वेदविधिस्तत्र वर्तयो भोजनानि च पानानि बस्तयश्चैव शस्तं वातानुलोमनं शकृतः पिण्डिकोद्वेष्ट प्रतिशाय शिरोर्जः ऊर्ध्ववायुः परिकर्तो हृदयस्योपरोधनं मुखेन विट्प्रवृत्तिश्च पूर्वोक्ताश्च स्मृताः अङ्गभङ्गाश्मरी बस्ति मेढ्रवङ्क्षणवेदनाः मूत्रस्य रोधात् पूर्वे च प्रायो रोगाः सदौषधम् वर्त्यभ्यङ्गवगाहश्च स्वेदनं बस्तिकर्म च अन्नपानं च विडभेदी विड्रोदोत्थेषु यक्ष्मषु मूत्रजेषु तु पाने च प्राग्भक्तं शस्यते घृतं जीर्णान्तकं चोत्तमया मात्रया योजनाद्वयम् अवपीडकमेतश्च संज्ञितं धारणात् पुनः उद्गारस्य रुचिकम्पो बिबन्धो हृदयो रसोः आध्मानकासहीद्माश्च हिद्माव तत्र भेषजम् शिरोर्तीन्द्रियदौर्बल्यं मन्यास्तम्भार्जितं तीक्ष्णधूमाञ्जनघ्राण नावनार्कविलोकनैः प्रवर्तयत् क्षुतिं सक्तां स्नेहस्वेदौ च शीलयेत् शोषाङ्गसादबाधिर्ह्य सम्मोहभ्रमरुद्गताः तृष्णाया निग्रहाः तत्र शीतः सर्वो विदिर्हिताः अङ्गभङ्गारुचिग्लानि कार्शशूलभ्रमाः क्षुधाः तत्र योज्यं लघु स्निग्धम् उष्णम् अल्पं च भोजनं निद्राया मोहमूर्धाक्षि गौरवालस्य जृम्बिकाः अङ्गमर्दश तत्रेष्ठः स्वप्नसंवाहनानि च कासस्य रोधात् वृद्धिः श्वासारुचिरुधामयाः शोषो हिद्मा च कार्योऽत्र कासः सुतरां विधिः गुल्मरुद्रोगसम्मोहः श्रमश्वासाद्विधारितात् हीतं विश्रमणं तत्र वातघ्नश्च क्रियाक्रमाः जृम्भयः क्षववद्रोगाः सर्वश्चानिर्जद्विधिः पीनसाक्षी शिरोरुद् अङ्गमन्यास्तम्भारुचिभ्रमाः सगुल्मा बाष्पतः तत्र स्वप्नमद्योप्रियः कथाः विसर्पकूटकुष्ठाक्षि कण्डुपाण्डवामयज्वराः सकाशश्वासरुल्लासव्यङ्गश्वैथमोपमेः गण्डूषधूमनाहारा वृक्षं भुक्त्वा तदुद्गमाः व्यायामः श्रुतिरस्रश्च शस्तं चात्र विरेचनं सक्षारलवनं तैलम् अभ्यङ्गार्थं च शस्यते शुक्रात् श्रवणं गुह्य वेदनाश्वैथज्वराः हृद्व्यथा मूत्रसङ्गाङ्गभङ्गवृद्ध्यश्मषण्डताः ताम्रचूडासुराशाली बस्त्यभ्यङ्गावगाहनं बस्तिशुद्धिकरैः सिद्धं भजेत् क्षीरं प्रियाः स्त्रियाः त्रुट्शूलार्थं तदिति क्षीणं विड्ममं वेगरोधिनं रोगाः सर्वेऽपि जायन्ति वेगोदीर्णधारणैः निर्दिष्टं साधनं तत्र भूयिष्ठं ये तु तान् प्रति ततश्चैकनिकधा प्रायः पवनो यत्प्रकुप्यति अन्नपानौषधं तस्य युञ्जतातोऽनुलोमनं धारयेत्तु सदा वेगान् हितैषी प्रेत्यचेह च लोभेर्षाद्वेषमात्सर्य रागादीनां जितेन्द्रियाः यतेच्च यथा कालं मलानां शोधनां प्रति अत्यर्थं सञ्चितास्ते हि क्रुद्धाः स्युः वितच्छिताः दोषाः कदाचित् कुप्यन्ति जितालङ्घनपाचनैः ये तु संशोधनैः शुद्धा न तेषां पुनरुद्भवाः यथा क्रमं यथा योगम् अमतम् ऊर्ध्वं प्रयोजयेत् रसायनानि सिद्धानि वृक्षयोगांशकालवित् भेषजक्षपिते पथ्यम् आहारैः ब्रूहणं क्रमात् शालिषष्टिकगोधूममुद्गमांसघृतादिभिः
रुद्यदीपनभैषज्य संयोगाद्रुपचित्तदैः साभ्यङ्गोद्वर्तनस्नाननिरूहस्नेहबस्तिभिः तथा सलभते शर्म सर्वपावकपाटवम् धीवर्णेन्द्रियवैमल्यं वृषतां दैर्घ्यमायुषः ये भूतविषवायवाग्निक्षतभङ्गादिसम्भवाः कामक्रोधभयाद्याश्च ते स्युरागन्तवो गदाः त्यागः प्रज्ञापराधानाम् इन्द्रियोपशमः स्मृतिः देशकालात्मविज्ञानं सद्वृत्त्यास्यानुवर्तनम् अनुत्पत्तेः समासेन विधिरेषा प्रदर्शिताः निजागन्तुविकाराणाम् उत्पन्नानां च शान्तये शीतोद्भवं दोषचयं वसन्ते विशोधयन् ग्रीष्मजभ्रकाले घनात्ये वार्षिकमाशु सम्यक् प्राप्नोति रोगान् ऋतुजानजातु नित्यं हिताहारविहारसेवी समीक्षकारी विषयेषु सक्तः दाता समसत्यपरं क्षमावान् आप्तोपसेवी च भवत्यरोगः इति सूत्रस्थाने चतुर्थोऽध्यायः।